अम्ती हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्थासि त्वमेव केवलं हर्थासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मे सत्यं वच्मि अवत्वं माम् अववक्तारम् अवस्त्रोतारम् अवधातारम् अवधातारम् अवानुचानमवशिष्यम् नमवशिष्यम् अवपश्चात्ता आतु अवपुरस्ता पुरस्ता आतु अवोत्तरात्ता आतु अव आतु अवचोर्ध्वात्ता आतु अवाधरात्ता आतु सर्वतो पाहि पाहि समं ता thank त्वं वाग्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सचिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त इलमेष्यति सर्वं जगदिदं तैः प्रत्येति त्वं भूमिरापो नलो भः त्वं चत्वारि वा आत्मधानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्म त्वं विष्णुस्तं रुद्रस्थम् इन्द्रस्तं अग्निस्तं वायुस्त्वं सूर्यस्तं स्तं ब्रह्मभूर्भवस्सुवरु गणादेमुच्चार्य वर्णादेस्वार परतर अर्धे ऐन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पो ऊर्वरूपम् अकारो मध्यमरूपम् अनुस्वारत्या आन्त्यरूपं बिन्दुरुत्तररूपं नादः संधानं संहिता सन्धिः सैषा गणेश विद्या गणकरुषि गायत्री छन्दः गणपति देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रदुण्डाय धीमहि तन्नो दन्ति प्रचोदया आतु एक